नमः संस्कृताय मित्राणि सुप्रभातं प्रियमित्राणि साम्प्रतं वार्ताः श्रूयन्ताम्। प्रथम राष्ट्रीय संशोधन प्रतिष्ठान सभा नवदेहली। अत्रत्य अनुसंधान राष्ट्रीय संशोधन प्रतिष्ठानस्य प्रथम शासक मंडलस्य सभायाः अध्यक्षतां प्रधानमंत्री श्री नरेंद्र मोदी स्वयकरोत्। सभायां शिक्षा मंत्री श्री धर्मेंद्र प्रधान वरिष्ठाधिकारिणो उपस्थिताः आसन्। ANRF इत्यस्य स्थापना राष्ट्रीय शिक्षा नीतेः 24-अधिक-2000 अस्य अनुशंसनेन अभवत्। अस्य उद्देश्यं देशस्य विश्वविद्यालयेषु महाविद्यालयेषु शोधन संस्थासु अनुसंधानस्य नवीनतां संस्कृतिं च पोषयितुं वर्तते। अनुसंधान राष्ट्रीय संशोधन प्रतिष्ठानं देशे वैज्ञानिक संशोधनस्य उच्चस्तरीय रणनीतिकीं दिशां प्रदातुं शिखरनिकायरूपेण कार्यं करोति। श्रोतारा, अग्रिमवार्तां वयं पुनः शृणुमः। द्विपक्षीय सभा सरणिः रियाद सऊदी अरेबिया देशस्य रियाद नगरे विदेशांग सचिवानां प्रथमः समावेशः सम्पन्नः। तत्र भारतेन सह गल्फ सहकारमण्डल्याः सदस्याः देशाः भागम् अवहन्। ब्रेजिल देशस्य विदेशांग सचिवः अपि समावेशे भागी अवर्तत। अस्मिन् समावेशे भारतस्य विदेशांग व्यवहार सचिव डॉक्टर जयशंकर विविध देशानां विदेशांग सचिवैः सह द्विपक्षीय सभासरणिम् एव अकरोत्। सः प्रादेशिक जागतिक समस्यानां विषये अचर्चत्। सऊदी अरेबिया देशस्य विदेशांग सचिवेन फैसल फरहान वर्येण सह वार्तालापस्य अवसरे जयशंकर द्विपक्षीय संबंध प्रगतिं पर्यशीलयत्। एवमेव उभावपि नायको जागतिक प्रादेशिक विषयाणां दृष्टिकोणस्य विनिमयं परस्परम् आकार्षताम्। शीघ्रमेव भारतदेशे सऊदी अरेबिया देशस्य प्रतिकृतिं स्वागतीकर्तुं जयशंकर वर्यः उत्सुकतां प्रादर्शयत्। तदनुसार कुवैत देशस्य विदेशांग सचिवेन अब्दुल्ला यायेन सह अभाषत। तत्र उभौ भयोत्पादन निग्रह विषये चर्चाम् अकुरुताम्। बहरैन देशस्य विदेशांग सचिवेन अब्दुल लतीफ फरशीदेन सह जयशंकरः द्विपक्षीय संबंधस्य धनात्मक मौल्यमापनम् अकुरुत। बहरैन देशे भारतीय समुदायस्य योगदानम् अपि उभौ अचर्चताम्। एवमेव ओमान देशस्य विदेशांग सचिवेन भद्राल्बुसौदी वर्येण सह भाषणावसरे सचिव भारतदेशेन सह ओमान देशस्य व्यूहात्मकं भागदायित्वविचारम् अकथयत्। प्रिय मित्राणि, अग्रिमवार्तां वयं पुनः पठामः। भारते सम्मिलन्तो नवदेहले जम्मूकाश्मीरयोः विधानसभायाः निर्वाचनार्थं वाक्चातुरी तीव्रा जाता। सर्वपक्षाः बृहत् प्रमाणे प्रचारं कुर्वन्तः सन्ति। केन्द्र रक्षणा सचिवः राजनाथ सिंह वर्यः भारतीय जनता पक्षस्य परतया रामबन मंडले सार्वजनिक सभाम् उद्दिश्य पाकिस्तानाक्रान्तस्य काश्मीर विषये POK भाषमाण भारतं प्रवेष्टुं तत्र स्थान समाह्वयत्। वयं भवतः मदीयान् भावयामः, परं पाकिस्तानीयाः भवतः विदेशीयान् इव पश्यन्ति इति अवदत्। जम्मू काश्मीरे अधिकाभिवृद्धिं कर्तुं भारतीय जनता पक्षं पुरस्कर्तुं निवेदनं च अकरोत्। प्रिय मित्राणि, अग्रिमवार्तां वयं पुनः श्रवणं कुर्मः। वयम् अग्रिमवार्तां त्रयो इस्रेल नागरिकाः हताः अलेन ब्रिकासिंग वेस्ट बैंक जॉर्डन मध्यस्थे सिम्नि त्रयो इस्रेली नागरिकाः गोलकास्त्रेण मारिताः। एतद् आक्रमणं गाजा मध्ये 11 मासानां सुदीर्घ युद्ध संबद्धम् इति इस्रेल अधिकारिणो असूचयन्। दलस्य योद्धानाम् उपरि गोलकास्त्रं प्रायुक्त। तदा त्रयः इस्रेल नागरिकाः मृताः। इस्रेली सैन्यम् आक्रमणकर्तारं गोलकास्त्रेण अमारयत्। मृताः सर्वे 50
वर्षीयाः इति इस्रेल् देशस्य म्यागेन् डेविड् आडम् रक्षणादलम् असूचयत्। जोर्डान् नगरस्य सर्वकारीय स्वाम्यस्य पेट्रा वार्ता संस्था गोल्कास्त्राक्रमण विषयं परिशीलयन् वर्तते। प्रियमित्राणि, अग्रिम वार्तां वयं पुनः शृणुमः। राष्ट्रीय तरण स्पर्धा मंगलूरु ज्येष्ठानां सप्तति अधिक अर्थात सप्ततितमी राष्ट्रीय तरण विजेत्री स्पर्धा मंगलूरु नगरे मंगलवासरे समारब्धा। इदं प्रथमतया राष्ट्रीय तरण स्पर्धायाः आतिथ्यं मंगलूरु नगरं निर्वहत् वर्तते। नगरस्य मेक्केरे तरणकेन्द्रे चतुर्दिनकालं तरणकूटं प्रचलति। 21-अधिक-2000तमे वर्षे कर्णाटकम् आतिथ्यं स्वीकरोत्। गतवर्षे भाग्यनगरे प्रवृत्तायां राष्ट्रीय तरण स्पर्धायां कर्णाटकस्य गणः विजेता सञ्जातः। श्रोतारः, अग्रिमवार्तां वयं पुनः शृणुमः। अग्रस्थाने अनुवर्तनम्। श्रीलङ्कास्य अवसरस्य आदिमेषु 8 मासेषु श्रीलङ्कादेशस्य प्रवासोद्यम क्षेत्रस्य प्रमुखमूलविपणिरूपेण भारतदेशः अग्रस्थानं समरक्षत्। अस्मिन् समये भारतदेशस्य 2 लक्षं जनाः श्रीलङ्कादेशम् अगमन्। श्रीलङ्कादेशस्य प्रवासोद्यम अभिवृद्धि प्राधिकारः प्रवासी जनानाम् अंकांशान् व्यमुञ्चत। गतवत्सरस्य अपेक्षया अस्मिन् वत्सरे अधिकतया जनाः श्रीलङ्कादेशस्य प्रवासम् अकुर्वन्। अनेन श्रीलङ्कादेशस्य प्रवासोद्यमाय अपि सम्यक् प्रवर्धितः अस्ति। श्रीलङ्कादेशे प्रवासोद्यम एव आर्थिकता वर्धने जीवातुभूतः अस्ति। अतः श्रीलङ्कादेशस्य प्रवासोद्यम क्षेत्रस्य अधिकारिणः अग्रिमे वत्सरे इतोपि अधिकान् भारतीयान् प्रवासिनः निरीक्षन्ते। लक्ष्यवेधने 21 पदकानि ह्यानोर्व। जर्मनी देशे प्रवृत्तायां विश्वबधिराणां लक्ष्यवेधन स्पर्धायां भारतगणः 7 स्वर्णपदकैः सह 7 रजत 7 कांस्य पदकानि प्राप्नोत्। उक्रेन गणः 7 स्वर्ण 5 रजत 6 कांस्य पदकानि प्राप्य द्वितीय स्थाने वर्तते। आतिथेयः जर्मनी गणः स्वर्ण 2 1 कांस्यम् 1 रजत पदकं प्राप्य तृतीय स्थानं प्राप्नोत्। भारतेन 13 लक्ष्यवेधकाः भागम् ऊढ्वा 16 विभागेषु 15 भागं स्वीकुर्वन्। 16 देशानां सप्ततिः स्पर्धिनः भागं स्वीकुर्वन्। प्रियमित्राणि, अग्रिमवार्तां वयं पुनः शृणुमः। साइबर सुरक्षा एवं राष्ट्रीय सुरक्षा नवोदये केंद्रीय गृहमंत्री अमित शाह 10 दिनांके सितंबर मासस्य 10मे दिनांके साइबर सुरक्षा राष्ट्रीय सुरक्षायाः अभिन्न भागः इति अवर्णयत्। केन्द्रेण साइबर अपराधस्य निवारणाय आगामिषु 5 वर्षेषु 5 सहस्राणि साइबर कमांडो प्रशिक्षितुं योजना कृता। सः नवदेहल्यां भारतीय साइबर अपराध समन्वय केन्द्रस्य प्रथम स्थापन दिने भासमानः साइबर सुरक्षां विना देशस्य प्रगतिः असम्भवः। देशस्य प्रगतेरसम्भवः साइबर अपराधस्य सीमा नास्ति। अतः सर्वे एकत्रे भवन्तु इति असूचयत्। श्रोतारः, पुनः वयं नूतनवार्तां शृणुमः। नरः विजेता न्यूयॉर्क अमेरिका देशे मुक्त टेनिस क्रीडाकूटं भानुवासरे सुसम्पन्नम् अभवत्। अमुष्मिन् सुप्रतिष्ठिते क्रीडाकूटे एषमः पुरुष विभागे इटली देशस्य प्रख्यातः क्रीडिता विश्वस्तरे प्रथम स्थान भाग जानिक सिन्नर प्रशस्ति अविन्दत। अंतिम क्रीडायां सः अमेरिका देशस्य टेलर फ्रेडजं पराजित्य बहुमान्यं पारितोषिकम् अगृह्णात्। महिला विभागे बेलारस देशस्य क्रीडित्रे विश्वस्तरे द्वितीय स्थान भाजना अरियाना सबलेंका अपि अमेरिका देशस्य क्रीडित्रीं जेसिका पेगुलां पराजित्य पारितोषिकम् अलभत।
प्रतिवत्सरमपि चत्वारि मुक्त टेनिस् क्रीडाकूटानि भवन्ति। तत्र विश्वविख्याताः टेनिस् क्रीडापटवः प्रशस्तये क्रीडन्ति। अस्मिन् वत्सरे आद्यन्तयोः ऑस्ट्रेलिया अमेरिका देशयोः मुक्त टेनिस् क्रीडाकूटयोः पुरुष विभागे महिला विभागे च एतावेव क्रीडितारो प्रशस्तिम् अलभेताम् इति कश्चन विशेषः। वत्सरादौ सम्पन्ने ऑस्ट्रेलिया मुक्त टेनिस् क्रीडाकूटे पुरुष विभागे सिन्नर, महिला विभागे सबलंका च एव प्रशस्तिम् अविन्देताम्। श्रोतार पुनः वयं वार्तां शृणुमः। योगिनं दर्शयन्तो भाययन्ते। विद्वान डॉक्टर वीडी हेगड़े मैसूरु। कुटिल राजनीत्या दासीकृता। कुटिल राजनीत्या दासीकृतः उत्तर प्रदेश जम्मू काश्मीर राज्ये च उत्तर प्रदेशेऽल्पसंख्याताः जम्मू काश्मीर राज्ये च बहुसंख्यातास्तान् मतदात्रे भाययन्ति योगिनम् आदित्यनाथं वारं वारं दर्शयन्तः। भारतैक्य विधातो बहुसंख्यातानां रक्षितुश्च योगिनः पराभवः तयोः उभयोः राज्ययोः समेषां प्रतिपक्षनेतॄणाम् इष्टतमः इति एतत् स्पष्टं विभाति। बुलडोजर बाबा इति ख्यातो योगिवर्यः दुष्कृतां विनाशाय कृतसंकल्पो भारतहिताय वाञ्छिततमः। उत्तर प्रदेशे आगामिनि मासे उपनिर्वाचनानि सम्पत्स्यन्ते। तेषु विजयार्थम् अल्पसंख्यातानां मतानि दुर्बलीकर्तुम् एषा उपक्रमः जम्मू काश्मीर राज्ये विधानसभा निर्वाचनानि सम्पत्स्यन्ते। तेषु विजयार्थम् एनसी कांग्रेस पक्षो भारतहितं पृष्ठतः कुरुतः। जम्मू काश्मीर राज्यस्यार्थे सप्तते अधिक-63तमस्य विधेः पुनः आनयनं स्वातन्त्र्यं संविधानं स्वतन्त्रो राष्ट्रध्वजस्य इति उभयोः चिन्तनम् एकम् एव इति भारताभिमानिनां प्रतिभाति। उभयोः पक्षयोः पाकिस्तान परता भारतैक्यं बाधते इति उच्यते इति अपि उच्यते। पृथक्करणवादिभिः सह मैत्रीं कृतवान् कांग्रेस पक्षः कीदृशं भारतं निर्मिष्यति इति प्रश्नः अस्ति एव। मोदी योगी वर्यो पृथक्करणवादिनां शत्रुस्तः, अतः तौ दर्शयन्तः प्रतिपक्षाः मतदात्रे भाययन्तः सन्ति इति कथ्यते। तयोर्विजयो बलीयस्त्वं च अल्पसंख्यानां हितं बाधेते इति तेषां मनांसि योगी भाईन मोदी भाईन च भूयो भूयः सम्पूर्य तद अभयं शाश्वत रक्षितुम् इच्छति। यथा कुटिला राजनीतिः पराभवं याति तथा मोदी योगिभ्याम् अत्र विषये प्रयतितव्यम् इति सविनयं निवेदयामि। प्रियमित्राणि, अद्यतनीयाः सर्वाः वार्ताः समाप्यन्ते सर्वाः वार्ताः अत्रैव। मिलामः पुनः अभिनववार्ताभिः सह वयं श्वः। नमः संस्कृताय। जयतु संस्कृतं, जयतु भारतं। नमो नमः।